अभिनन्दनं च। अस्तु, सर्वेषां कृते नमः संस्कृताय। अहमस्मि भवतां प्रशिक्षकः। इदानीम् आन्लैन् कक्षायां स्वागतमस्ति। इदानीं भवन्तः पश्यन्तु, कथामाध्यमेन अद्य वयं चर्चां कुर्मः। यथा भवन्तः जानन्ति एव, गतकक्षायाम् अस्माकं किं जातम् आसीत्। गतकक्षायां तत्र अस्माकं द्वितीया विभक्तिविषये सम्यक्तया चर्चा अभवत्। तो द्वितीया विभक्तौ चर्चा तु जाता, किन्तु तत्र अभ्यासः अपि करणीयः भवति। तो अद्य वयम् अभ्यासं कुर्मः कथामाध्यमेन। आरम्भे एव, कक्षायाः आरम्भे कथामाध्यमेन वयम् अद्य द्वितीया विभक्तौ अभ्यासं कुर्मः। इदानीं भवन्तः पश्यन्तु, अस्माकं भ्रातरश्च भगिन्यः बान्धवा च स्वागतम् अभिनन्दनं च। इदानीम् आरवः ग्राम गच्छति, तो ग्रामं गच्छति। तत्र सः एकं वृक्ष पश्यति, वृक्षं पश्यति, है ना। यत्र यत्र द्वितीया तत्र वयं कुर्मः। अस्तु, यत्र यत्र आवश्यकता अस्ति इत्युक्ते तत्र रिक्तस्थानम् अस्ति अथवा तस्य वर्णः यदस्ति तत् किञ्चित् भिन्नम् अस्ति। अतः अवधानपूर्वकं भवन्तः पश्यन्तु, थोड़ा ध्यानपूर्वक हम लोग देखेंगे यहाँ द्वितीया विभक्ति कहाँ कहाँ लगानी है। यही है अभ्यास हमारा। आइए बंधुओं, आगे बढ़ते हैं। वृक्षः आरवं पृच्छति, वृक्षः आरवं पृच्छति। पुनः भो बालक अत्र किं करोति? सः वदति अहं फलम् इच्छामि, मैं फल चाहता हूँ। पुनः वृक्षः विशालः अस्ति। आरवः वृक्षं सिंचति, वृक्ष विशाल है, आरव वृक्ष को सिंचता है। अग्रे वृक्षः पुनः पृच्छति भवान् किं किम् इच्छति इति वदतु। वृक्ष फिर पूछता है आप क्या क्या चाहते हैं, इति वदतु, बोले। आरवः वदति, पुनः आरव बोलता है, कहता है। उसने कहा अहम अहम, तत्र भवन्तः पश्यन्तु, अहम दुग्धम् इच्छामि, कन्दुकम् इच्छामि, नूतन वस्त्रम् इच्छामि, चाकलेहम् इच्छामि, पयोहिमम् इच्छामि, है ना, द्विचक्रिकां क्रीडनकं च इच्छामि। पश्यतु किं किं। नमो नमः महोदयः। नमो नमः, नमो नमः। अहं किं किम् इच्छामि? दुग्धं, कन्दुकं, नूतनवस्त्रं, चाकलेहं, पयोहिमं, द्विचक्रिकां क्रीडनकं च इच्छामि। अस्तु, इदानीं भवन्तः वदन्तु यत् भवन्तः किं किम् इच्छन्ति, खादन्ति अथवा पश्यन्ति। यथा अहं स्वस्य विषये वदामि, अहं रसगोलकम् इच्छामि अथवा अहं रसगोलकं खादामि, अहं रामायणं पश्यामि, है ना। एकमेकं वाक्यं, एकमेकं वाक्यम्। अस्तु, शीघ्रं वदन्तु, अहं किं किम् इच्छामि, अहं किं किम् इच्छामि। यथा अहं भगवद्गीताम् इच्छामि, अहं रामायणं पठामि, अहं विद्यालयं गच्छामि, अहं चाकलेहं खादामि, है ना, अहं साहित्य दर्पणं पठामि। हाँ, शोभनम, संस्कृतं पठामि। बहुत सुंदरम संजीवनी भगिनी, बहुत सुंदर। और अन्य लोग भी बोले इसी प्रकार। वेदं पठामि। हाँ, थोड़ा सा एक विषय का ध्यान रहे, जब थोड़ा मेरा एक विषय का ध्यान रहे, जब भी कोई बोले तो हम लोग उसका सुनेंगे पहले, तो आनंद आएगा ना। हाँ, इस प्रकार से जितनी कक्षा में जुड़े हैं हम लोगों के पास 20-25 वाक्य आ जाएंगे, है ना। अस्तु, अनमोल जी आप कहें। अनमोल जी। अहं द्विचक्रिकां चलामि। द्विचक्रिकां चालयामि, ऐसा। अस्तु, अहं द्विचक्रिकां चालयामि। हाँ, द्विचक्रिकां, सुंदरम। अनुज जी कहें। महोदय, हाँ, अहम् अभिज्ञानशाकुन्तलं पठामि। बहु समीचीनं, सुंदरम। अग्रे अन्यः कश्चन। महोदय, हाँ, धैर्य वदतु। मुझे पसंद आना को संस्कृत में कैसे बोलेंगे? तत्र वाक्य वदतु भवान्। शोभनं। न एवं नास्ति, वाक्य वदतु भवान्। धैर्य, भवान् वाक्य वदतु, तदहं वदामि। अहं
अहम दर्शनम पठामि। रोचते, मह्यम संस्कृतम रोचते, पसंद पसंद होने के अर्थ में रोचते, अच्छा लगता है। अहम विषयम पठामि। हाँ संस्कृतम रोचते। हाँ, संस्कृतम रोचते या संस्कृत पसंद है, संस्कृत अच्छा लगता है। मह्यम संस्कृतम महोदय, रोचते। अहम वृक्ष कटिकम पठामि। हाँ, पठतु मृक्षकटिकम, बहुत सुंदरम। महोदय, हाँ अहम भोजनं करोमि। हाँ, खादतु भोजनं, प्रकोष्ठे एकाकी अस्ति, खादतु इदानीम्। अग्रे अन्यः कश्चन? अहम प्रकाशम पठामि। हाँ, अस्तु, समीचीनं, चलतु। अहम चायं पियामि। पिबामि, अंकुश जी, अहम चायं पिबामि, ऐसा होगा। अहम चाकलेहम इच्छन्ति। अहम चाकलेहम अद्य इच्छामि, इच्छामि। अद्य अहम भगवद्गीतां पारायणं करोमि। कृतवती। हाँ, कृतवती, सुन्दरं सुन्दरं, कृतवती अथवा करोमि, उभौ अपि सम्यक् अस्ति, बहु सुन्दरं। कृतवती। अद्य एकादशी अस्ति न। हाँ, अतः एकादशी अस्ति, अतः तन्निमित्तम् एषा भगिनी पारायणं कृतवती। वस्तु वयमपि पारायणं कृतवन्तः खलु। चलतु अग्रे चलामः। महोदय, सफला एकादशी। अहम आपणं गच्छामि। आपणं गच्छामि, अस्तु, चलतु। अनुज जी म्यूट भवतु, अनुज जी म्यूट करें कृपया। चलतु चलतु चलतु, अहम सुन्दरं। शिवराज विजयं पठामि। हाँ, पर्याप्तम अस्ति, धन्यवाद। अभी आप लोग म्यूट कर लेंगे। चलिए आगे बढ़ते हैं हम लोग। अभी इदानीं समाप्तम् अस्ति। इदानीं वयम् अग्रे चलामः। यथा भवन्तः जानन्ति एव, इदानीम् एकं नूतनं विषयम् आगच्छति, और यदा नूतनं विषयं वयं पठितुम् अग्रे गच्छामः तदा किञ्चित् अस्माकं बुद्धौ आगच्छेत्, तन्निमित्तम् अवधानेन वयं पश्यामः। अत्र यहाँ है ना, फिर कुत्र, महोदय कहाँ। क्रियताम्। हाँ, अवधानी शब्दस्य किमर्थम्? अवधानेन इत्युक्ते ध्यान से, ध्यान करते हुए, ध्यान से, ऐसा अवधान इति मतलब ध्यान करके। चलो, या ध्यानेन अपि वक्तुं शक्नुमः, चिन्ता नास्ति। तो अत्र यहाँ, पुनः किमग्रे अस्ति, तत्र वहाँ, अत्र यहाँ, तत्र वहाँ, है ना। कुत्र, कहाँ, अन्यत्र, दूसरी जगह, सर्वत्र, सब जगह। थोड़ा सा ध्यानपूर्वक हम लोग पहले इस विषय को समझेंगे, है ना, ध्यान दीजिएगा। अत्र, अत्र, यहाँ, तत्र, वहाँ, है ना। कुत्र, कहाँ, अन्यत्र, दूसरी जगह, सर्वत्र, सर्वत्र, सब जगह। अभी हम लोग प्रयोग भी करेंगे। प्रयोगम अपि वयं कुर्मः। एकवारं पहले आरंभे पश्यामः। स्थानवाचकानि अव्ययानि, एतानि कानि अव्ययानि सन्ति? एतानि स्थानवाचकानि अव्ययानि सन्ति। ये स्थानवाचक अव्यय हैं। जैसे एक बार मैं पुनः बताता हूँ। अत्र, यहाँ, तत्र, वहाँ, कुत्र, कहाँ, अन्यत्र, दूसरी जगह, सर्वत्र, सब जगह, एकत्र, एक जगह, एकत्र, एक जगह। इदानीं वयम् अग्रे चलामः। भवन्तः पश्यन्तु बान्धवाः, अव्ययलक्षणम्, अव्ययलक्षणम्। इदानीं वयम् अव्ययलक्षणविषये चर्चां कुर्मः। तत्र किमस्ति? सदृशं त्रिषु लिङ्गेषु सर्वासु च विभक्तिषु वचनेषु च सर्वेषु यद् न व्ययति तद् अव्ययम्। सदृशं त्रिषु लिङ्गेषु सर्वासु च विभक्तिषु वचनेषु च सर्वेषु यद् न व्ययति तद् अव्ययम्। तत्र किमस्ति? सदृशं त्रिषु लिङ्गेषु, तीनों लिंगों में एक समान हो, सर्वासु च विभक्तिषु, और सभी विभक्तियों में भी, और सभी वचनों में भी, सर्वेषु यद् न व्ययति तद् अव्ययम्, जो अपने रूप को न बदले वो अव्यय कहलाता है। यद् न व्ययति तद् अव्ययम् इत्युक्ते अव्यय शब्दाः स्वस्य रूपं न परिवर्तयन्ति। ते वदन्ति अहं न परिवर्तनं करोमि, अहं व्ययं न करोमि, इत्युक्ते अहं खर्च न करोमि। यद् अस्माकं स्वरूपं तदेव स्वरूपम अहम आगच्छामि। जो मेरा स्वरूप है उसी रूप में मैं आपके वाक्य में आऊँगा। यदि चलता है तो बोले, अन्यथा हम गच्छामि। एवं ते वदन्ति न व्ययं करोमि, यद् न व्ययं करोति तद् अव्ययम् इति उच्यते। कथं भवन्ति एतस्मिन् विषये वयं चर्चां कुर्मः। इदानीं वयं पश्यामः
कति प्रकाराः भवन्ति, अव्ययं अथवा अव्ययानि कति प्रकाराणि भवन्ति। तो आहत्य भ्रातरश्च भगिन्यः भवन्तः जानन्ति एव खलु, अतः अहं वक्तुकामो अस्मि। अत्र अस्ति सर्वनामवाचकानि अव्ययानि, है ना। कुतश्चित् ध्वनि आगच्छति, कहीं से ध्वनि आ रही है, माइक को म्यूट कर लीजिए, स्वस्य पिधानं करोतु। हाँ, कदाचित् एवं भवति न, वर्चुवल् क्लास् मध्ये अथवा एतद् अस्माकम् आन्लैन् कक्षा मध्ये किं भवति, कम्युनिकेशन् यद् अस्माकं वाणी अस्ति यावद् स्पष्टं गच्छति और पुनः स्क्रीन् प्रेजेण्टेशन् तावद् आनन्दः आगच्छति पठने। अतः किञ्चित् वयं सावधानेन अग्रे चलामः। इदानीं भवन्तः पश्यन्तु, अव्ययानि सर्वनामवाचकानि अव्ययानि एकं, द्वितीयः कालवाचकानि अव्ययानि, तृतीयं स्थानवाचकानि अव्ययानि, चतुर्थं कृदन्तानि अव्ययानि, पंचम संख्यावाचकानि अव्ययानि। इदानीं तु वयम् एतदेव पश्यामः। तत्र वयम् आरम्भे किं पठितवन्तः, एतेषु अव्ययपदेषु वयं किं पठितवन्तः, भवन्तः स्मरन्ति खलु। अस्माकं किम् आसीत्, तत्र किम् आसीत्, स्थानवाचकानि अव्ययानि। इसके पहले हम लोगों ने स्थानवाचक अव्यय के पदों को देखा था, या अव्यय पदों को देखा था, उन्हीं पे हम लोग चर्चा करते हैं। आइए बंधुओं आगे चलते हैं। इदानीं तेषां प्रयोगं कथं कुर्मः, एतत् विषये वयम् इदानीं ज्ञातुम् अग्रे चलामः। खगः अत्र अस्ति, खगः अत्र अस्ति, खगः कुत्र अस्ति, खगः अत्र अस्ति, खग यहाँ है, कुत्र अस्ति कहाँ है, अत्र अस्ति यहाँ है। अस्तु, पुनः चषकः, चषकः कुत्र अस्ति, चषकः अत्र अस्ति, चषक यहाँ है, चषकः कुत्र अस्ति, चषकः अत्र अस्ति। ऐसा अग्रे वयं यदा गच्छामः, इदानीम् अहम् एकं वाक्यम् इतोपि वक्तुकामोऽस्मि। अत्र भवन्तः पश्यन्तु, बालः, बालः अत्र अस्ति, बालः कुत्र अस्ति, कुत्र कहाँ, बालः अत्र अस्ति यहाँ है। तो अत्र किम किम अस्ति, यहाँ जो कुछ उदाहरण हम लोगों ने देखा, इसके अलावा हम लोग जिस कमरे में बैठे हुए हैं, जिस जगह पर उपस्थित हैं, आप कल्पना करिए कि वहाँ अत्र क्या क्या है, अथवा यत्र भवन्तः उपविष्टवन्तः यस्मिन् प्रकोष्ठे तत्र भवन्तः इदानीं सर्वत्र अवलोकनं कुर्वन्तु कि अत्र किं किम् अस्ति। यथा यत्र अहम् अस्मि यस्मिन् प्रकोष्ठे, तत्र दूरवाणी अस्ति, है ना, दूरवाणी अस्ति, पुस्तकम् अस्ति, है ना, गोलदीपः अस्ति, व्यजनम् अस्ति, है ना, वातायनम् अस्ति, है ना, अहम् अस्मि। तो अत्र वातायनम्, अत्र गोलदीपः, एक क्षणं तिष्ठन्तु,